श्रीगणेशाय नमः। अथ श्री विष्णुस्तोत्रम्। राजा उवाच। श्रियः कान्त नमस्तेस्तु श्रीपते पीतवाससे श्रीद श्रीश श्रीनिवास नमस्ते श्रीनिकेतन। आद्यं पुरुषमीशानं सर्वेशं सर्वतोमुखं निष्कलं परमं देवं प्रणतोऽस्मि सनातनम्। शब्दातीतं गुणातीतं भावाभावविवर्जितं निर्लेपं निर्गुणं सूक्ष्मं सर्वज्ञं सर्वभावनम्। प्रावीणमेघप्रतीकाशं गोब्राह्मणहिते रतं सर्वेषामेव गोप्तारं व्यापिनं सर्वभाविनम्। शङ्खचक्रधरं देवं गदामूषलधारिणं नमस्येऽहं हृषीकेशं सर्वपापहरं हरिम्। नागपर्यङ्कशयनं क्षीरोदार्णवशायिनं नमस्येऽहं हृषीकेशं सर्वपापहरं हरिम्। पुनस्त्वां देवदेवेशं नमस्ये वरदं विभुं सर्वलोकेश्वरं विष्णुं मोक्षकारणमव्ययम्। आदिदेवं जगत्कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करं सर्वभक्तेष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमीशं भजे। सर्वदा लोककल्याणपारायणं देवगोविप्ररक्षार्थसद्विग्रहं दीनहीनात्मभक्ताश्रयं सुन्दरं सत्यनारायणं विष्णुमीशं भजे। दक्षिणे यस्य गङ्गा शुभा शोभते राजते सारमायस्य वामे सदा। यः प्रसन्नाननो भाति भव्यच्युतं सत्यनारायणं विष्णुमीशं भजे। सङ्कटे सङ्गरे यं जनः सर्वदा स्वात्मभीनाशनाय स्मरेत् पीडितः। पूर्णकृत्यो भवेत् यत्प्रसादाच्युतं सत्यनारायणं विष्णुमीशं भजे। वाञ्छितं दुर्लभं यो ददाति प्रभुः साधवे स्वात्मभक्ताय भक्तिप्रियः। सर्वभूताश्रयं तं हि विश्वम्भरं सत्यनारायणं विष्णुमीशं भजे। ब्राह्मणः साधुवैश्यश्चतुङ्गध्वजो ये भवन् विश्रुतायस्य भक्त्यामरा। लीलया यस्य विश्वं ततं तं विभुं सत्यनारायणं विष्णुमीशं भजे। येन चा ब्रह्मबालतृणं धार्यते सृज्यते पाल्यते सर्वमेतज्जगत्। भक्तभावप्रियं श्रीदयासागरं सत्यनारायणं विष्णुमीशं भजे। सर्वकामप्रदं सर्वदा सत्प्रियं वन्दितं देवविन्दैर् मुनीन्द्रार्चितं पुत्रपौत्रादिसर्वेष्टदं शाश्वतं सत्यनारायणं विष्णुमीशं भजे। अष्टकं सत्यदेवस्य भक्त्या नरः भावयुक्तो मोदाय त्रिसन्ध्यं पठेत्। तस्य नश्यन्ति पापानि तेनाग्निना इन्धनानीव शुष्काणि सर्वाणि वै। राजा उवाच। श्रियः कान्त नमस्तेस्तु श्रीपते पीतवाससे श्रीद श्रीश श्रीनिवास नमस्ते श्रीनिकेतन। आद्यं पुरुषमीशानं सर्वेशं सर्वतोमुखं निष्कलं परमं देवं प्रणतोऽस्मि सनातनम्। शब्दातीतं गुणातीतं भावाभावविवर्जितं निर्लेपं निर्गुणं सूक्ष्मं सर्वज्ञं सर्वभावनम्। प्रावीणमेघप्रतीकाशं गोब्राह्मणहिते रतं सर्वेषामेव गोप्तारं व्यापिनं सर्वभाविनम्। शङ्खचक्रधरं देवं गदामूषलधारिणं नमस्येऽहं हृषीकेशं सर्वपापहरं हरिं। नागपर्यङ्कशयनं क्षीरोदार्णवशायिनं नमस्येऽहं हृषीकेशं सर्वपापहरं हरिम्। पुनस्त्वां देवदेवेशं नमस्ये वरदं विभुं सर्वलोकेश्वरं विष्णुं मोक्षकारणमव्ययम्। आदिदेवं जगत्कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करं सर्वभक्तेष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमीशं भजे। सर्वदा लोककल्याणपारायणं देवगोविप्ररक्षार्थसद्विग्रहं दीनहीनात्मभक्ताश्रयं सुन्दरं सत्यनारायणं विष्णुमीशं भजे। दक्षिणे यस्य गङ्गा शुभा शोभते राजते सारमायस्य वामे सदा। यः प्रसन्नाननो भाति भव्यच्युतं सत्यनारायणं विष्णुमीशं भजे। सङ्कटे सङ्गरे यं जनः सर्वदा स्वात्मभीनाशनाय स्मरेत् पीडितः। पूर्णकृत्यो भवेत् यत्प्रसादाच्यतं सत्यनारायणं विष्णुमीशं भजे। वाञ्छितं दुर्लभं यो ददाति प्रभुः साधवे स्वात्मभक्ताय भक्तिप्रियः। सर्वभूताश्रयं तं हि विश्वम्भरं सत्यनारायणं विष्णुमीशं भजे। ब्राह्मणः साधुवैश्यश्चतुङ्गध्वजो ये भवन् विश्रुतायस्य भक्त्यामरा। लीलया यस्य विश्वं ततं तं विभुं सत्यनारायणं विष्णुमीशं भजे। येन चा ब्रह्मबालतृणं धार्यते सृज्यते पाल्यते सर्वमेतज्जगत्। भक्तभावप्रियं श्रीदयासागरं सत्यनारायणं विष्णुमीशं भजे। सर्वकामप्रदं सर्वदा सत्प्रियं वन्दितं देववृन्दैः मुनीन्द्रार्चितं पुत्रपौत्रादिसर्वेष्टदं शाश्वतं सत्यनारायणं विष्णुमीशं भजे। अष्टकं सत्यदेवस्य भक्त्या नरः भावयुक्तो मुदाय त्रिसन्ध्यं पठेत्। तस्य नश्यन्ति पापानि तेनाग्निना इन्धनानीव शुष्काणि सर्वाणि वै। राजा उवाच। श्रियः कान्त नमस्तेऽस्तु श्रीपते पीतवाससे श्रीद श्रीश श्रीनिवास नमस्ते श्रीनिकेतन। आद्यं पुरुषमीशानं सर्वेशं सर्वतोमुखं निष्कलं परमं देवं प्रणतोऽस्मि सनातनम्। शब्दातीतं गुणातीतं भावाभावविवर्जितं निर्लेपं निर्गुणं सूक्ष्मं सर्वज्ञं सर्वभावनम्। प्रावीणमेघप्रतीकाशं गोब्राह्मणहिते रतं सर्वेषामेव गोप्तारं व्यापिनं सर्वभाविनम्। शङ्खचक्रधरं देवं गदामूषलधारिणं नमस्येऽहं हृषीकेशं सर्वपापहरं हरिं। नागपर्यङ्कशयनं क्षीरोदार्णवशायिनं नमस्येऽहं हृषीकेशं सर्वपापहरं हरिम्। पुनस्त्वां देवदेवेशं नमस्ये वरदं विभुं सर्वलोकेश्वरं विष्णुं मोक्षकारणमव्ययम्। आदिदेवं जगत्कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करं सर्वभक्तेष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमीशं भजे। सर्वदा लोककल्याणपारायणं देवगोविप्ररक्षार्थसद्विग्रहं दीनहीनात्मभक्ताश्रयं सुन्दरं सत्यनारायणं विष्णुमीशं भजे। दक्षिणे यस्य गङ्गा शुभा शोभते राजते सारमायस्य वामे सदा। यः प्रसन्नाननो भाति भव्यच्युतं सत्यनारायणं विष्णुमीशं भजे। सङ्कटे सङ्गरे यं जनः सर्वदा स्वात्मभीनाशनाय स्मरेत् पीडितः पूर्णकृत्यो भवेत् यत्प्रसादाच्युतं सत्यनारायणं विष्णुमीशं भजे। वाञ्छितं दुर्लभं यो ददाति प्रभो साधवे स्वात्मभक्ताय भक्तिप्रियः। सर्वभूताश्रयं तं हि विश्वम्भरं सत्यनारायणं विष्णुमीशं भजे। ब्राह्मणः साधुवैश्यश्चतुङ्गध्वजो ये भवन् विश्रुता यस्य भक्त्यामरा। लीलया यस्य विश्वं ततं तं विभुं सत्यनारायणं विष्णुमीशं भजे। येन चा ब्रह्मबालतृणं धार्यते सृज्यते पाल्यते सर्वमेतज्जगत्। भक्तभावप्रियं श्रीदयासागरं सत्यनारायणं विष्णुमीशं भजे। सर्वकामप्रदं सर्वदा सत्प्रियं वन्दितं देववृन्दैर्मुनीन्द्रार्चितं पुत्रपौत्रादिसर्वेष्टदं शाश्वतं सत्यनारायणं विष्णुमीशं भजे। अष्टकं सत्यदेवस्य भक्त्या नरः भावयुक्तो मोदाय त्रिसन्ध्यं पठेत्। तस्य नश्यन्ति पापानि तेनाग्निना इन्धनानीव शुष्काणि सर्वाणि वै। राजा उवाच। श्रियः कान्त नमस्तेस्तु श्रीपते पीतवाससे श्रीद श्रीश श्रीनिवास नमस्ते श्रीनिकेतन। आद्यं पुरुषमीशानं सर्वेशं सर्वतोमुखं निष्कलं परमं देवं प्रणतोऽस्मि सनातनम्। शब्दातीतं गुणातीतं भावाभावविवर्जितं निर्लेपं निर्गुणं सूक्ष्मं सर्वज्ञं सर्वभावनम्। प्रावीणमेघप्रतीकाशं गोब्राह्मणहिते रतं सर्वेषामेव गोप्तारं व्यापिनं सर्वभाविनम्। शङ्खचक्रधरं देवं गदामूषलधारिणं नमस्येऽहं हृषीकेशं सर्वपापहरं हरिं। नागपर्यङ्कशयनं क्षीरोदार्णवशायिनं नमस्येऽहं हृषीकेशं सर्वपापहरं हरिं। पुनस्त्वां देवदेवेशं नमस्ये वरदं विभुं सर्वलोकेश्वरं विष्णुं मोक्षकारणमव्ययम्। आदिदेवं जगत्कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करं सर्वभक्तेष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमीशं भजे। सर्वदा लोककल्याणपारायणं देवगोविप्ररक्षार्थसद्विग्रहं दीनहीनात्मभक्ताश्रयं सुन्दरं सत्यनारायणं विष्णुमीशं भजे। दक्षिणे यस्य गङ्गा शुभा शोभते राजते सारमायस्य वामे सदा। यः प्रसन्नाननो भाति भव्यच्युतं सत्यनारायणं विष्णुमीशं भजे। सङ्कटे सङ्गरे यं जनः सर्वदा स्वात्मभीनाशनाय स्मरेत् पीडितः। पूर्णकृत्यो भवेत् यत्प्रसादाच्युतं सत्यनारायणं विष्णुमीशं संभजे। वाञ्छितं दुर्लभं यो ददाति प्रभुः साधवे स्वात्मभक्ताय भक्तिप्रियः। सर्वभूताश्रयं तं हि विश्वम्भरं सत्यनारायणं विष्णुमी संभजे। ब्राह्मणः साधुवैश्यश्चतुङ्गध्वजो ये भवन् विश्रुतायस्य भक्त्यामरा। लीलया यस्य विश्वं ततं तं विभुं सत्यनारायणं विष्णुमी संभजे। येन चा ब्रह्मबालतृणं धार्यते सृज्यते पाल्यते सर्वमेतज्जगत्। भक्तभावप्रियं श्रीदयासागरं सत्यनारायणं विष्णुमी संभजे। सर्वकामप्रदं सर्वदा सत्प्रियं वन्दितं देववृन्दैर्मुनीन्द्रार्चितं। पुत्रपौत्रादिसर्वेष्टदं शाश्वतं सत्यनारायणं विष्णुमी संभजे। अष्टकं सत्यदेवस्य भक्त्या नरः भावयुक्तो मोदाय त्रिसन्ध्यं पठेत्। तस्य नश्यन्ति पापानि तेनाग्निना इन्धनानीव शुष्काणि सर्वाणि वै। राजा उवाच। श्रियः कान्त नमस्तेस्तु श्रीपते पीतवाससे श्रीद श्रीश श्रीनिवास नमस्ते श्रीनिकेतन। आद्यं पुरुषमीशानं सर्वेशं सर्वतोमुखं निष्कलं परमं देवं प्रणतोऽस्मि सनातन। शब्दातीतं गुणातीतं भावाभावविवर्जितं निर्लेपं निर्गुणं सूक्ष्मं सर्वज्ञं सर्वभावना। प्रावीणमेघप्रतीकाशं गोब्राह्मणहिते रतं सर्वेषामेव गोप्तारं व्यापिनं सर्वभाविना। शङ्खचक्रधरं देवं गदामूषलधारिणं नमस्येऽहं हृषीकेशं सर्वपापहरं हरिं। नागपर्यङ्कशयनं क्षीरोदार्णवशायिनं नमस्येऽहं हृषीकेशं सर्वपापहरं हरिं। पुनस्त्वां देवदेवेशं नमस्ये वरदं विभुं सर्वलोकेश्वरं विष्णुं मोक्षकारणमव्ययम्। आदिदेवं जगत्कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करं सर्वभक्तेष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमी संभजे। सर्वदा लोककल्याणपारायणं देवगोविप्ररक्षार्थसद्विग्रहं दीनहीनात्मभक्ताश्रयं सुन्दरं सत्यनारायणं विष्णुमी संभजे। दक्षिणे यस्य गङ्गा शुभा शोभते राजते सारमायस्य वामे सदा। यः प्रसन्नाननो भाति भव्यच्युतं सत्यनारायणं विष्णुमी संभजे। सङ्कटे सङ्गरे यं जनः सर्वदा स्वात्मभिनाशनाय स्मरेत् पीडितः। पूर्णकृत्यो भवेत् यत्प्रसादाच्यतं सत्यनारायणं विष्णुमी संभजे। वाञ्छितं दुर्लभं यो ददाति प्रभुः साधवे स्वात्मभक्ताय भक्तिप्रियः। सर्वभूताश्रयं तं हि विश्वम्भरं सत्यनारायणं विष्णुमी संभजे। ब्राह्मणः साधुवैश्यश्चतुङ्गध्वजो ये भवन् विश्रुतायस्य भक्त्यामरा। लीलया यस्य विश्वं ततं तं विभुं सत्यनारायणं विष्णुमी संभजे। येन चा ब्रह्मबालतृणं धार्यते सृज्यते पाल्यते सर्वमेतज्जगत्। भक्तभावप्रियं श्रीदयासागरं सत्यनारायणं विष्णुमी संभजे। सर्वकामप्रदं सर्वदा सत्प्रियं वन्दितं देववृन्दैर्मुनीन्द्रार्चितं। पुत्रपौत्रादिसर्वेष्टदं शाश्वतं सत्यनारायणं विष्णुमी संभजे। अष्टकं सत्यदेवस्य भक्त्या नरः भावयुक्तो मुदाय त्रिसन्ध्यं पठेत्। तस्य नश्यन्ति पापानि तेनाग्निना इन्धनानीव शुष्काणि सर्वाणि वै। राजा उवाच। श्रियः कान्त नमस्तेस्तु श्रीपते पीतवाससे। श्रीद श्रीश श्रीनिवास नमस्ते श्रीनिकेतन। आद्यं पुरुषमीशानं सर्वेशं सर्वतोमुखं निष्कलं परमं देवं प्रणतोऽस्मि सनातन। शब्दातीतं गुणातीतं भावाभावविवर्जितं निर्लेपं निर्गुणं सूक्ष्मं सर्वज्ञं सर्वभावना। प्रावीणमेघप्रतीकाशं गोब्राह्मणहिते रतं सर्वेषामेव गोप्तारं व्यापिनं सर्वभाविना। शङ्खचक्रधरं देवं गदामूषलधारिणं नमस्येऽहं हृषीकेशं सर्वपापहरं हरिं। नागपर्यङ्कशयनं क्षीरोदार्णवशायिनं नमस्येऽहं हृषीकेशं सर्वपापहरं हरिं। पुनस्त्वां देवदेवेशं नमस्ये वरदं विभुं सर्वलोकेश्वरं विष्णुं मोक्षकारणमव्ययम्। आदिदेवं जगत्कारणं श्रीधरं लोकनाथं विभुं व्यापकं शङ्करं सर्वभक्तेष्टदं मुक्तिदं माधवं सत्यनारायणं विष्णुमी संभजे। सर्वदा लोककल्याणपारायणं देवगोविप्ररक्षार्थसद्विग्रहं दीनहीनात्मभक्तानां। भक्ताश्रयं सुन्दरं सत्यनारायणं विष्णुमीशं भजे। दक्षिणे यस्य गङ्गा शुभा शोभते राजते सारमायस्य वामे सदा। यः प्रसन्नाननो भाति भव्यच्युतं सत्यनारायणं विष्णुमीशं भजे। सङ्कटे सङ्गरे यं जनः सर्वदा स्वात्मभिनाशनाय स्मरेत् पीडितः। पूर्णकृत्यो भवेत् यत्प्रसादाच्यतं सत्यनारायणं विष्णुमीशं भजे। वाञ्छितं दुर्लभं यो ददाति प्रभुः साधवे स्वात्मभक्ताय भक्तिप्रियः। सर्वभूताश्रयं तं हि विश्वम्भरं सत्यनारायणं विष्णुमीशं भजे। ब्राह्मणः साधुवैश्यश्चतुङ्गध्वजो ये भवन् विश्रुतायस्य भक्त्यामरा। लीलया यस्य विश्वं ततं तं विभुं सत्यनारायणं विष्णुमीशं भजे। येन चा ब्रह्मबालतृणं धार्यते सृज्यते पाल्यते सर्वमेतज्जगत्। भक्तभावप्रियं श्रीदयासागरं सत्यनारायणं विष्णुमीशं भजे। सर्वकामप्रदं सर्वदा सत्प्रियं वन्दितं देववृन्दैर् मुनीन्द्रार्चितं पुत्रपौत्रादिसर्वेष्टदं शाश्वतं सत्यनारायणं विष्णुमीशं भजे। अष्टकं सत्यदेवस्य भक्त्या नरः भावयुक्तो मुदाय त्रिसन्ध्यं पठेत्। तस्य नश्यन्ति पापानि तेनाग्निना इन्धनानीव शुष्काणि सर्वाणि वै।